प्रकृतिं मोहिनीं शिता महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिता भजत्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यदन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चापन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं प्रकृहं यज्ञः फलाहमहौषधम् मन्त्रोऽहमहमेवाज्यम् अहमग्निरहं पुत्रम् पितामहस्य जगतो माता दाता पितामहः वेद्यं पवित्रमोङ्कार उत्साहयजुरेव च गतिर्भक्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभवस्त्रयस्थानं विधानं बीजमव्ययम् तपाम्यहमहौवर्षं वीर्यं सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन वैविध्यमानो महाभूतः यज्ञैर्विश्वा सद्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यानि देवभोगान् एतं भुक्त्वा स्वर्गलोकं विशालम् क्षीणे पुण्ये मर्त्यलोकं विशन्ति ये मन्त्रैः धर्ममनुप्रपन्ना गतागतं कामकामाः लभन्ते अनन्याश्रयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् ये चन्द्रदेवता भक्ता यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्यविधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वे तस्मादेतत्त्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनश्रेयः ततो यान्ति परां गतिम् यः शास्त्रविधिमुत्सृज्य यत्तते कामकारकः न स सिद्धिमवाप्नोति न सुखं न परां गतिम् तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यौ व्यवस्थितौ शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः। श्रीमद्भगवद्गीता अथ सप्तदशोऽध्यायः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः येषां निष्ठा तु का कृष्णा सत्त्वमापो रजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। योगयुक्तात्मा विमुक्तो मामुपैष्यसि समोऽहं सर्वभूतेषु न मे द्वेषोऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु प्राप्यम्
योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रययोगो नाम चतुर्दशोऽध्यायः।